किमेकं दैवतं लोके किं वाप्येकं परायणं स्तुवन्तं कं कमर्चन्तं पाप्नुयुर्ना नवं शुभं को धर्म सर्वधर्माणां भौतं परमो मतः किं जपन्मुच्यते जन्तुर्जन्म संसारबन्धनात् श्रीभीष्मवाच जगत्प्रभुं देवदेवमनन्तं पुरुषोत्तमं स्वन्नाम सहस्रेण पुरुषोस्ततो स्थितः तमेव चाच नित्यं भक्त्या पुरुषमव्ययं ध्यायं स्तुवन्मच्यंश्च व्यजमानस्तमेव च अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं सुवन्नित्यं सर्वदुःखादिको भवेत् ब्रह्मण्यं सर्वधर्मग्नं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम् एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्ता पुण्डरीकाक्षं स्वे रचेन्नरं सदा परमम्य महातेज परमम्य महातपः परमम्य महाब्रह्म परमम्य परायणं पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं दैवतं देवतानां च भूतानां यो व्यापिता यत् सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिन् च परमं यान्ति पुनरेव युगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णुं नाम सहस्रमेव शृणु पापभयापहम् यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः